श्रीललिता पञ्चरत्नम् प्रातः स्मरामि लितावदनारविन्दम् बिम्बादरम् मृदुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनम् मणिकुण्डलाढ्यम् मन्दस्मितम् मृगमदोज्ज्वलपालदेशम् प्रातर्भजामि लिताभुजकल्पवल्लीम् रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्य हेमवलयाम् गदशोभमानाम् पुण्ड्रेक्षु चापकुसुमेषु स्तृणिर्धधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्ठधाननिरतम् भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनालाञ्छनाढ्यम् प्रातस्तुवे परशिवाम् ललिताम् भवानीम् त्रयम् तवेद्यविभवाम् करुणानवाद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूता विद्येश्वरी निगमवाङ्मनसातिदूरा प्रातर्वदामि ललिते तव पुण्यनामा कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जननी जननीपरेति वाग्धेवतेति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदम् ललिताम्बिकायाः सौभाग्यदं सुललितम् पठति प्रभाते तस्मै दधाति ललिता झटिति प्रसन्ना विद्यां श्रियं कीर्तिम् इति भगवतः कृतौ श्रीललितापञ्चरत्नम्